सहस्रशीर्षापुरुषः सहस्राक्षसहस्रपाद् स्वभामिं विश्वदा वृत्वा अत्यतिष्ठद्दिशाङ्गुलम् पुरुषैवेदकम् सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनात्रोहति एतावान् स्वमहिमा अतोऽध्यायागुष्यपुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्येहाभवात्मनः ततो विश्वन्निक्रामतो शासनार्शने अभि तस्माद्राडजायत विराजो अधिपुरुषः जातोऽत्यरिच्छत पश्चाद्भविमधोपुरः यत्पुरुषेण हविषः देवायज्ञमतन्वत वसन्तास्यासीदाज्यम् ग्रीष्मयध्वश्रद्धभिः सप्तास्याजन्वरधयः त्रिसप्तशमिति कृताः देवायज्ञम् तन्वानाः अभद्रम् पुरुषम् वशम् तञ्जज्ञम् परेषु प्रोक्षन्नो पुरुषम् जातमकृतः तेन देवाय चिन्ता साध्यार्षयश्चये तस्माद्यज्ञात् सर्वभूतः संहृतम् पृषदाज्यम् पुशोगस्ताग्रेवायव्यानो आरण्यान् ग्राम्याश्रये तस्माद्यज्ञात् सर्वभूतः अर्थः सामान्यजिघ्निरे छन्दाकंसजिघ्निरे तस्मात् यजस्तस्माज्जायत तस्मादश्वा जायन्त एकेचो भय्यादतः गावोजिघ्निरे तस्मात्।